हि गणपति गजवक्र गजानन् विकटविनायकमूषकवाहन् नादप्रतिष्ठित नमस्तु ते प्रभु गौरिपुत्र शुभशुभगुणकानन् द्वे मातुर् दुर्जदेवेन्द्रा कपिलकविशकीर्ति अखिलेन्द्रा शशिवर्णं श्वे पिता सर्वात्मन् सर्वेषु शुभानन् लम्बकर्ण् लम्बोदर भुपति धूम्रवण् भुवनपति देवादेव चतुर्भुज वरप्राद स्कन्दपूर्वजं ज्येष्ठ सुमुख स्वरूप उद्वण्ड उमा प्रिये रौद्र रूप ओङ्कार रुद्र प्रिये वरद विनायक विद्या वारि विगन हरो विघन विनाश